सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सुशीलः बुद्धिमान् तरुणः उद्योगम् अन्विष्यन् सः उज्जयिनीम् आगतवान्। मार्गे तेन धनिकस्य धनदत्तस्य गृहं प्राप्तं। तत्र निःशुल्कम् अन्नदानं प्रचलति स्म, किन्तु सुशीलः तस्य स्वीकारं निराकृतवान्। तदा तत्रत्याः अधिकारिणः अवदन्, इतः बुभुक्षितः सन् यदि कोऽपि गच्छेत् तर्हि अस्माकं स्वामी अस्वस्थचित्तः भवेत्, अतः कृपया भोजनं क्रियताम् इति। एतादृशं दानं दातुम् अहङ्कारस्य वृद्ध्यै भवेत्, न तु देशहिताय इति अवदत् सुशीलः। एतत् श्रुत्वा क्रुद्धाः तत्रत्याः सेवकाः सुशीलं धनदत्तसमीपं नीतवन्तः। किमर्थम् अत्र भोजनं न कृतं भवता इति पृष्टवान् धनदत्तः। प्रतिदिनं यदेतत् अन्नदानं महता प्रमाणेन प्रचलति तेन जनाः अलसाः भवन्ति। एतस्मिन् देशे बहवः धनिकाः भवान् इव एव अन्नदानं कुर्वन्ति इति श्रूयते। एतत् देशस्य श्रेयसे न। एतत् अनवगच्छन् राजा वस्तुतः मूर्खः एव इति अवदत् सुशीलः। राज्ञः निन्दनम् असमानः धनदत्तः सुशीलं राज्ञः आस्थानं प्रति अनयत्। राज्ञा पृष्टः सुशीलः अवदत्, महाराजा, महता प्रमाणेन यत् अन्नदानं प्रचलति तस्मात् युवकाः अलसाः जाताः सन्ति। एतस्य प्रत्यक्षपरिणामः सैन्ये जायते। यदि शत्रुराजः आक्रमणं कुर्यात् तर्हि भवता शूराः युवकाः न प्राप्येरन् एव। अतः देशे उद्योगावसराः वर्धनीयाः, न तु अन्नदानव्यवस्था इति। मम शासनं निन्दन् एषः मूर्खः कारागारे स्थाप्यताम् इति आदिशत् राजा। एतदवसरे तत्र शत्रुदेशीयाः गुप्तचराः अपि आसन् सामान्यवेषं धृत्वा। ते ततः प्रतिगत्य एतां वार्तां स्वराज्यम् अश्रावयन्। शत्रुराजः हठात् आक्रमणम् अकरोत्। एतस्मात् उज्जयिनी कष्टे निपतिता। उज्जयिन्याः सैन्यम् अल्पं दुर्बलं च, शत्रुदेशस्य सैन्यं प्रबलं समर्थं च। अन्यं मार्गम् अपश्यन् राजा सुशीलं कारागारात् विमोच्य क्षमां सम्प्रार्थ्य कष्टपरिहारमार्गम् अपृच्छत्। तदा सुशीलः अवदत्, मम पिता अत्र परिहारमार्गं सूचयेत् इति। भटाः झटिति गत्वा सुशीलस्य पितरम् आनीतवन्तः। सर्वं श्रुत्वा सुशीलस्य पिता अवदत्, गजस्य उपरि सुवर्णनाणकस्यूतान् आरोप्य शत्रुसैन्यस्य मध्ये पात्यताम्। शत्रुसैनिकाः यदा नाणकसङ्ग्रहणे रताः भवेयुः तदा हठात् आक्रमणं क्रियताम् इति। उज्जयिनीराजेन तथैव कृत्वा जयः प्राप्तः। शत्रुराजः बद्धः अभवत्। शत्रुराजेन युद्धस्य व्ययस्य वार्षिककरस्य च दानम् अङ्गीकृतम्। अतः उज्जयिनीराजः तं बन्धनात् मोचितवान्। शत्रुराजः उज्जयिन्याः जयस्य कारणं जानन् तरुणं सुशीलं स्वस्य मन्त्रिणम् अकरोत्। तस्य पितरम् उज्जयिनीराजः मार्गदर्शकत्वेन नियुक्तवान्।